आं भगिनि। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। वन्दे वृन्दावनचरं वल्लवी जनवल्लभम् जयन्ती सम्भवं धाम वै जयन्ती विभूषणम्। नमः सर्वेभ्यः। यादवाभ्युदयः इत्यस्मिन् महाकाव्ये प्रथमे सर्गे सप्ततितमं श्लोकम् अद्य वयं पठिष्यामः। सद्यः एव अस्माभिः भगवतः पूर्वम् आभरणानां शोभां दृष्टवन्तः। ततः परम् अङ्गसौन्दर्यम् आभरणसौन्दर्यम् अतिरिच्यते इति दृष्टम्। अङ्गसौन्दर्यस्य अपेक्षया आभरणानां सौन्दर्यम् अवरं स्थानमेव प्राप्नोति इति। अधुना भगवतः आयुधानां विषये उच्यते। किमुच्यते अत्र? भगवान् यदा दर्शनं प्रायच्छत् तेभ्यः देवेभ्यः तदा सः शङ्खचक्रगदापाणिः इति सर्वायुध अलङ्कृतः, सर्वायुध शोभी तत्र सः प्रादुरभूत्। चक्रायुधमेव आयुधानां राजा उच्यते किल, श्रेष्ठः आयुधः। तर्हि चक्रायुधं च अन्यान् आयुधान् च दृष्ट्वा भगवन्तं दृष्ट्वा च देवानां जय आशा समधिका अभवत् इत्यस्मिन् श्लोके वर्ण्यते। अधुना वयं श्लोकं पठामः। उत्तेजितजयोत्साहम् आयुधैरनघोद्यमैः आयुधैरणघोद्यमैः शौर्यविक्रमशक्त्यायै सहजैः स्वगुणैरिव उत्तेजितजयोत्साहमायुधैरनघोद्यमैः शौर्यविक्रमशक्त्याद्यैः सहजैः स्वगुणैरिव। पदच्छेदः। उत्तेजितजयोत्साहम् आयुधैः अनघोद्यमैः शौर्यविक्रमशक्त्याद्यैः सहजैः स्वगुणैः इव। अन्वये वयम् अध्याहारं कुर्मः पूर्वतनश्लोकात्। ते ददृशुः। एवमेव रघुवंशे अपि सुदक्षिणादिलीपयोः आश्रमगमनावसरे तौ जग्मतुः इति बहुषु श्लोकेषु अनन्तरम् अनुवर्तते। सः अन्वयः अध्याह्रियते। तथैव
अत्रापि ते ददृशुः इति इदानीं पञ्चषष्ट्भ्यः श्लोकेभ्यः एवं वयं पश्यन्तः स्मः। तर्हि तं ददृशुः, ते देवाः तं ददृशुः, तं भगवन्तं विष्णुं ददृशुः। कीदृशं तं विष्णुं ददृशुः? उत्तेजितजयोत्साहं तम्। कैः उत्तेजितजयोत्साहं तं ददृशुः? आयुधैः। कीदृशैः आयुधैः? इव स्वगुणैः इव। कीदृशैः स्वगुणैः? शौर्यविक्रमशक्त्याद्यैः। पुनः कीदृशैः स्वगुणैः? सहजैः स्वगुणैः। पुनः कीदृशैः स्वगुणैः? अनघोद्यमैः। एतानि विशेषणपदानि शौर्यविक्रमशक्त्याद्यैः इति विहाय इतर विशेषणपदद्वयमस्ति किल, सहजैः अनघोद्यमैः इति। एतत् विशेषणद्वयं गुणस्य विषये अपि अन्वयं प्राप्नोति, आयुधविषये अपि अन्वयं प्राप्नोति। इदानीम् अन्वयः अनघोद्यमैः शौर्यविक्रमशक्त्याद्यैः सहजैः स्वगुणैः इव आयुधैः उत्तेजितजयोत्साहं तं विष्णुं ते ददृशुः इति अन्वयः। प्रतिपदार्थं पश्यामः। अनघोद्यमैः, अघः इत्युक्ते पापम् इति एकः अर्थः, दुःखम् इति अपरः अर्थः, व्यसनम् इति अर्थः। अत्र येषां व्यर्थता एव न भवति, वितथाः न भवन्ति आयुधाः, अमोघाः भवन्ति। इत्युक्ते तेषां वैफल्यमेव न भवति, सर्वदा साफल्यमेव भवति। तर्हि तादृशैः गुणैः अनघोद्यमैः इत्युक्ते अमोघप्रयोगैः भगवतः कारुण्यगुणं गुणः कदापि वितथं न भवति किल। एवम् एकैकमपि गुणं पश्यामः चेत् ज्ञानम्, ऐश्वर्यं, बलं, शीलं, सौशील्यं, सौलभ्यं, वात्सल्यम् इति अनन्तकल्याणगुणाः सन्ति। तत्र षड्गुणाः तु प्रामुख्येन उच्यन्ते। ज्ञान, बल, ऐश्वर्य, वीर्य, शक्तिः, तेजः इति अपरिमिततया वर्तन्ते यस्मिन् सः भगवान् इति। एते गुणाः अपरे अन्ये कल्याणगुणाश्च अपरिमिततया विलसन्ति। कदापि एते गुणाः विफलाः न भवन्ति। तदेव अत्र उच्यते अनघोद्यमैः अवितथोद्योगैः। कदापि एते विफलाः न भवन्ति। पुनः कीदृशैः तैः गुणैः? शौर्य विक्रम शक्त्याद्यैः। शौर्यं जानीमः, शूरस्य भावः शौर्यं, शूरत्वं, पराक्रम, सामर्थ्य। अत्र शक्तिः नाम सामर्थ्यं। तत् प्रभृतिभिः गुणैः। सहजैः, कृत्रिमगुणाः न, अथवा अक्वयर्ड् गुणाः इति न सन्ति। स्वभावसिद्धाः एते गुणाः, नित्ययुक्ताः भगवान् एतैः गुणैः। एवं सहजैः गुणैः। अनन्तरम् अस्ति आयुधैः। स्वगुणैः इव आयुधैः। इव कारः अत्र भवेत्। अत्र उपमा दर्शिता अस्ति। गुणानां सादृश्यम् आयुधैः कल्प्यते। अत्र स्वगुणैः इव आयुधैः। यथा भगवतः गुणाः अनवद्याः दोषरहिताः, तथा आयुधाः अपि
सर्वदा कार्यं कुर्वन्ति एव, कदापि विफलाः न भवन्ति। तैः आयुधैः हेतिभिः उत्तेजितजयोत्साहम् उत्कटीभूत सुरजयोद्योगम् इति उच्यते अत्र व्याख्याने। तन्नाम भाविकाले सुराणां निश्चितदयं जयं द्योतयन्तं तं भगवन्तं ते दृष्टवन्तः। शीघ्रमेव भाविकाले भविष्यति देवानां जयः निश्चितः अस्ति इव ते आयुधाः शोभन्ते विलसन्ति विश्वासं प्रयच्छन्ति देवेभ्यः। तादृशं भगवन्तं ते ददृशुः, ते दृष्टवन्तः। अत्र तात्पर्यं पश्यामः। भगवतः शौर्य पराक्रम सामर्थ्यादयः गुणाः अवितथाः, तन्नाम विफलाः कदापि न भवन्ति, अनफेलिंग इति वदामः। एवमेव तदीयाः सुदर्शनादयः हेतयः आयुधाः अमोघोद्यमाः। यदा एकवारम् आयुधं निर्गतं हस्तात् तर्हि तद् कार्यं कृत्वा एव प्रत्यागच्छति। तासां हेतीनाम् आयुधानां दर्शनमात्रेण सुराणां जयोत्साहः समेधितः अभिवृद्धः। तादृशम् उद्धूतजयोत्साहम्, उद्धूतम् इत्युक्ते इदानीम् उत्तेजितम् इति उक्तं किल, अधिकम् अभवत्। उद्धूतजयोत्साहं भगवन्तं ते देवाः ददृशुः। अत्र विशेषांशाः सन्ति केचन। शौर्यविक्रमशक्त्याद्यैः इति उक्तम्। शौर्यविक्रमशक्त्याद्यैः गुणैः इति उक्तम्। अत्र शौर्यं नाम बलम् इति अस्मिन् सन्दर्भे उच्यते। शौर्यस्य बलमस्ति चेत् किं पोटेन्शियल् भवति किल, तत् प्रयोगे यद् बलं भवति तदेव विक्रमः इति पदेन अत्र उच्यते। शौर्यस्य विषयेषु प्रयोगः विक्रमः पराक्रमः। यदा तद् आक्षन् मध्ये क्रियान्वितं भवति तदा बलमेव पराक्रमः उच्यते। विष्णुसहस्रनाम भाष्ये श्री आदिशंकर भगवत्पादः अपि विक्रमः इति पदस्य व्याख्यानं करोति। विचक्रमे जगत्तेन विक्रमः, जगतः प्रमाणं कृतवान् भगवान् त्रिभिः पदैः, तेन कारणेन विक्रमः इति नाम। अनन्तरं विना क्रमते इति विक्रमः। अतः विना पदम् अव्ययं नास्ति, विः इति पक्षी इत्यर्थः। गरुडेन क्रमते इति विक्रमः इति एकम् अपरं व्याख्यानं तत्र प्रदत्तम् आदिशंकर भगवत्पादैः। पुनः शक्तिः नाम सामर्थ्यम् इत्यत्र अर्थः। आयुधैः इति उक्तम्। एकं तु गुणः, द्वितीयं यथा एते गुणाः अवितथाः भवन्ति तथैव आयुधाः अपि अमोघाः सर्वदा कार्यं कुर्वन्ति एव। तेषां वैफल्यस्य प्रश्नः एव न उदेति। तर्हि तैः आयुधैः ते अभिवृद्धजयोत्साहं भगवन्तं ते दृष्टवन्तः। आयुध्यते अनेन इति आयुधाः आङ् उपसर्गपूर्वक, आङ् इति पूर्वपदं, युद्ध इति धातुतः निष्पन्नम् एतत् पदम्। आयुधानां त्रयः भेदाः भवन्ति। प्रहरणानि, पाणिमुक्तानि, मन्त्रमुक्तानि इति त्रयः भेदाः। प्रह्रियते, प्रहरति, खड्गादीनि तेन ताडयन्ति किल, प्रहारं कुर्वन्ति। हस्ते गृहीत्वा
केवलं प्रहारः क्रियते। तर्हि खड्गादयः आयुधाः प्रहरणाः उच्यन्ते, प्रहरणानि। पाणिमुक्तानि चक्रादीनि, पाणितः मुच्यते, सः आयुधः पाणितः दूरीभूय गत्वा शत्रुं मारयित्वा प्रत्यागच्छति। तर्हि पाणिमुक्तानि चक्रादीनि। तृतीयं मन्त्रमुक्तानि शरादीनि, बाणाः। श्रीरामः यथा बाणप्रयोगं करोति, अर्जुनः अपि मन्त्रोच्चारणपूर्वकं बाणप्रयोगान् कुर्वन्ति। स्वामी वेदान्तदेशिकः षोडश आयुधस्तोत्रम् इति एकं स्तोत्रं रचितवान्। तत्र भगवतः करेषु अष्टभुज भगवान्, अष्टभुज इति एकः काञ्चीपुरे एकः देवालयः, तत्र षोडश आयुधानि तत्र भगवतः करेषु विलसन्ति। तेषाम् आयुधानाम् आवलिः एव अत्र दीयते। षोडश आयुधस्तोत्रे यथा क्रमं तेन एव क्रमेण अत्र आयुधानां नामानि केवलानि अत्र उक्तानि। चक्रं, सुदर्शनं चक्रं, परशुः, कुन्तः, कुन्तः नाम स्पियर् इति भवति, दण्डः, बेटन् अथवा स्टाफ् इति वदन्ति, अंकुशः, शतवक्त्राग्निः, अग्निं वमति, शतमुखैः अग्निं वमति सः आयुधः, खड्गः, नन्दकः इति भगवतः विष्णोः खड्गस्य नाम, शक्तिः इति आयुधं, शङ्खः इति पाञ्चजन्यः इति तस्य नाम, धनुः, धनुषः नाम शार्ङ्गं, पाशः, तत्र स्वामी देशिकः आश्चर्येण वदति, पाश भगवतः अयं पाशः लूस् इति वदन्ति किल, एषः पाशः संसारपाशविमोचनः इति वदति। स्थिरः, फलः, वज्रम्। अत्र भगवद्गीतायाम् आयुधानाम् अहं वज्रम् इति भगवान् वदति विभूतियोगे, किन्तु अत्र व्याख्याने उक्तम् अदधीच्यस्थिसम्भवं वज्रम्। कारणम् इन्द्रदेवस्य हस्ते अपि वज्रायुधं भवति। तत् केन निर्मितं? दधीचि महर्षेः अस्थिभिः निर्मितं। किन्तु भगवतः करे विद्यमान वज्रायुधः अदधीच्यस्थिसम्भवम् इति। गदा, कौमोदकी इति नाम, मुसलः, पेसल् इति वदन्ति, त्रिशूलम् इति एते आयुधाः तत्र स्तोत्रे प्रोक्ताः। एवं तादृशविविधैः आयुधैः भगवान् शुशुभे। पदविवरणं पश्यामः। अनघोद्यमैः, अनघाः उद्यमाः येषां ते अनघोद्यमाः तैः। अर्थः भवति उत्साहः इति अपि भवति, प्रयत्नः इति भवति, उद्योगः इति अर्थः भवति। शौर्यविक्रमशक्त्याद्यैः, शक्त्यादिभिः इति नास्ति, शक्त्याद्यैः, आदौ भवाः आद्याः। शौर्यं, शूरस्य भावः शौर्यं, शौर्यं विक्रमः शक्तिश्च, शौर्यविक्रमशक्तयः, शौर्यविक्रमशक्तयः आद्याः येषां ते, येषाम् इत्युक्ते केषां? गुणानां। शौर्यविक्रमशक्त्याद्याः तैः, तैः गुणैः, स्वभावसिद्धैः, स्वस्य भावः स्वभावः इति करणीयं पूर्वम्।
स्वगुणैः स्वस्य गुणाः स्वगुणाः तैः उत्तेजितजयोत्साहम् जयनिमित्तकः उत्साहः जयोत्साहः उत्तेजितः तेजयति इति क्रिया भवति शार्पेन् करोति इति अर्थे भवति तेजयति उत् उपसर्गपूर्वक तस्य तप् प्रयोगः उत्तेजितः जयोत्साहः यस्य सः उत्तेजितजयोत्साहः अत्र द्वितीयायां श्लोके पदप्रयोगः अस्ति अतः उत्तेजितजयोत्साहं तं ते देवाः ददृशुः इति अत्र अस्मिन् श्लोके आयुधानां गुणसादृश्यवर्णनात् गुणैः सह सादृश्यवर्णनात् उपमालङ्कारः श्लोकमेकवारं पठामः उत्तेजितजयोत्साहम् आयुधैरनघोद्यमैः शौर्यविक्रमशक्त्याद्यैः सहजैः स्वगुणैरिव अधुना अद्य तु एकः श्लोकः एव अस्माभिः पठ्यङ्कारम् 9षष्टितमे श्लोके इति चिन्तयामि सः अलङ्कारः तत्र प्रयुज्यते तद् विषये किञ्चित् पश्यामः आम् 9षष्टितमे श्लोके काव्यलिङ्ग अलङ्कारः नाम किम् कुवलयानन्दे पुनः श्री अप्पय्य दीक्षितः एव अस्य ग्रन्थस्य अपि कर्ता अत्र यादवाभ्युदयः इति ग्रन्थस्य व्याख्यानकर्ता अत्र अलङ्कारग्रन्थकर्ता काव्यलिङ्गे किं लक्षणं किम् उच्यते समर्थनीयस्य अर्थस्य काव्यलिङ्गं समर्थनम् जितोऽसि मन्दकन्दर्प मच्चित्तेऽस्ति त्रिलोचनः द्वितीयपङ्क्तौ उदाहरणं प्रथमपङ्क्तौ लक्षणम् समर्थनीयस्य समर्थनापेक्षस्य यत् स्टेट्मेंट समर्थनम् अपेक्षते अर्थस्य समर्थनं काव्यलिङ्गं नाम अलङ्कारः समर्थनीयस्य अर्थस्य समर्थनं यत् समर्थयितुं योग्यमस्ति यत्किमपि पदं वा वाक्यं वा तस्य समर्थनं क्रियते तत्र काव्यलिङ्ग अलङ्कारः उच्यते यत्र समर्थनीयस्य समर्थनापेक्षस्य अर्थस्य केनापि पदार्थेन वा वाक्येन वा समर्थनं भवेत् तत्र काव्यलिङ्गालङ्कारः भवति इति एतस्य विवरणम् अत्र उदाहरणेन अवगच्छामः हे मूढकन् अत्र अस्ति किल जितोऽसि मन्दकन्दर्प मच्चित्तेऽस्ति त्रिलोचनः त्रिलोचनः शिव परमशिवः मम मनसि सन्निधिं करोति मम चित्ते अतः हे कंदर्प हे मंद मया त्वं जितः असि इति वदति सधैर्यं वदति सः वदति हे मूढ कंदर्प त्वं जितः असि मया मम चित्ते त्रिलोचनः अस्ति इदानीम् अत्र वाक्यम् एतस्य परिशीलनं कुर्मः मदनजयः कीदृशं कार्यं दुष्करं कार्यं मदनस्य उपरि जयप्राप्तिः अत्यन्तं कठिना प्रायः सर्वोऽपि मानवः तं जितवान् अस्ति न केवलं जितवान् अपि तु तं भस्मीकृतवान् किल शिवः
शिवः एव तत्र समर्थः। अतः हे कन्दर्प त्वं मया जितः असि, मम बलेन न, मच्चित्ते त्रिलोचनः अस्ति, मम अन्तःकरणे मदनदाहकः त्रिलोचनः सन्निधिं करोति इति अनेन वाक्येन एतस्य समर्थनं कृतं। कस्य समर्थनं कृतं? जितोऽसि इत्यस्य। इदानीं तद् कार्यं कठिनं, तर्हि कथं भवति इति संशये उदिते तस्य वाक्यस्य समर्थनं अनेन वाक्येन क्रियते। भवति समर्थकः सः हेतुः वाक्यार्थः भवितुम् अर्हति अथवा पदार्थः भवितुम् अर्हति। मच्चित्तेऽस्ति काव्यलिङ्गालङ्कारः। एतद् वाक्यखण्डः त्रिलोचनः मच्चित्ते अस्ति इति समग्रमपि वाक्यं तत्र हेतुकः भवति। अतः काव्यलिङ्गालङ्कारः श्लोकं स्वीकृत्य पश्यामः। अस्माभिः गतवर्गे पठितः श्लोकः आरञ्जित जगन्नेत्रैः अन्योन्य परिकर्मितैः अङ्गैः इति श्लोकः। अस्य श्लोकस्य सामान्य अर्थः अस्माभिः आरम्भे अपि दृष्टम्। अतुल्य सौन्दर्येण परस्परं प्रसादयद्भिः सकल जगन्मोहकैः अतः एव आभरणेभ्यः अपि सुन्दरतरैः ददृशुः। अत्र पदार्थहेतुक काव्यलिङ्गालङ्कारः उच्यते। कथम् इति पश्यामः। अत्र आभरणानां किं जातम्? अनुकल्पितभूषणम् इति उक्तम्। आभरणानां स्थानम् अवरम् अभवत्। केषाम् अपेक्षया? अङ्गानाम् अपेक्षया। तर्हि अत्र केन पदेन समर्थनं क्रियते? केवलम् आभरणं केन पदेन अमितसौन्दर्यादि अङ्गविशेष भूषणानाम् अनुकल्पितत्वे भजते इति कारणेन अतः अलङ्कारः अस्माभिः एका उक्तिः अपरस्य उक्तेः समर्थनं करोति। One statement substantiates the other. तत्रापि अस्माभिः दृष्टमासीत्। उदाहरणार्थं हनुमान् अब्धिमतरत् किं दुष्करं महात्मनाम् इति। तत्रापि एकं स्टेट्मेंट अपरस्य उक्तेः समर्थनं करोति। अत्रापि एवमेव अस्ति। तर्हि उभयोः मध्ये भेदः कः इति विषये किञ्चित् चिन्तनं कुर्मः। अग्रिमवर्गे वयम् एतस्मिन् विषये पश्यामः। हनुमान् अब्धिं तरति इत्यत्र अर्थान्तरन्यासं काव्यलिङ्गं नास्ति।
सत्यमेव तदेव अर्थान् तत्रापि उक्तिद्वयम् अस्ति किल एकम् अन्यस्य विशेषणस्य विशेषणस्य सामान्यत्वेन सामान्यस्य विशेषणत्वेन अर्थान्तरन्यासेन सामान्य उक्तिः विशेषोक्तिः कदाचित् विशेषणस्य उक्तेः पोषणं करोति कदाचित् विशेषोक्तिः सामान्यस्य पोषणं करोति समर्थनम् अथवा पोषणं करोति पुष्टिं करोति किन्तु अत्रापि किञ्चित् सामर्थ्य समर्थनीय समर्थकभावः अत्रापि अस्ति तत्रापि अस्ति तर्हि कः भेदः इति अस्माभिः चिन्तनीयं तदग्रे पश्यामः अस्तु भगिनि पूर्वस्मिन् श्लोके यथा दत्तमस्ति तादृशम् अत्र नास्ति वा भगिनि तदपि तेन अलङ्कारेण एव निर्मितमस्ति इति न वा कस्मिन् श्लोके एतद् सुकुमार सुखस्पर्श सुगन्धिभिः अलङ्कृतं तत्र अलङ्कारः कथं भवति भगिनि एतादृशं नास्ति वा काव्यलिङ्ग अलङ्कारं नास्ति वा भगिनि तत्र तु अस्माभिः दृष्टम् इति चिन्तयामि सः अलङ्कारः तत्र तु उत्प्रेक्षा तत्र रूपकम् उत्प्रेक्षा इव अस्तु यतः कविना भगवतः विग्रहः एव गुणानाम् उद्यानम् इव तद् कल्प्यते कल्पना क्रियते अतः तत्र उत्प्रेक्षा भवति गुणानाम् उद्यानं भगवतः विग्रहे आरोपितं तत्र रूपकं तत्र प्रसूनाः तत्र पुष्पाणि विभिन्नाः गुणाः तत्र पुष्पभूषणानि पुष्पाणि इव सन्ति इति तत्र उत्प्रेक्षा अस्तु भगिनि धन्यवादः अस्तु कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेंकटेशाय वेदान्तगुरवे नमः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति शांति शांतिः मुत्तुलक्ष्मी भगिनी एतस्य विवरणम् अग्रिमवर्गे किञ्चित् अलङ्कार